निरन्तरमहं भजे। तथा चित्रया यजेत पशुकामः अत्र आरम्भणीयं। चित्रापदं प्राजापत्यनामधेयम्। इदं कस्य उदाहरणं? वाक्यभेदभयात् कर्मनामधेयत्वं स्थाप्यते किल। नामधेये निमित्तचतुष्टयं श्रूयते वा तत्र? तत्प्रख्य तद्व्यपदेश यौगिकवाक्यभेदैः चतुर्भिः नामत्वं प्रतिपादितम् इति आरब्धम्। तत्प्रख्यशास्त्रात् कर्मनामधेयत्वम् इत्यत्र एकम् उदाहरणम् अग्निहोत्रं जुहोति। तद्व्यपदेश इत्यत्र श्येनेन अभिचरण्यजेत इत्युदाहरणम्। अनन्तरं मत्वर्थलक्षणाय तत्प्रख्य तद्व्यपदेश यौगिक इत्यत्र किम् उदाहरणं? सोमेन यजेत वा? तत्प्रख्य तद्व्यपदेश यौगिकवाक्यभेदैः उद्भिदा यजेत इत्युदाहरणं। यौगिक इत्यत्र मत्वर्थलक्षणाभयादित्यपि वक्तुं शक्यते। उद्भिदा यजेत उदाहरणं। वाक्यभेदभयात् कर्मनामधेयत्वम् अत्र चित्रया यजेत इत्यनेन उच्यते। चित्रया यजेत पशुकामः इत्यत्र चित्रापदं प्राजापत्यनामधेयं। प्राजापत्य इति शब्दस्य प्रजापतिदेवतासम्बन्धी यागः इत्यर्थः। तस्य यागस्य नामधेयं चित्रा इति शब्दः तस्य यागस्य नामधेयम् इति उच्यते। तस्य उत्पत्तिवाक्यं पश्यतु। दधिमधुघृतमापो धानाः तण्डुलाः तत्संसृष्टं प्राजापत्यम् इति अस्ति। ಇದು उत्पत्तिवाक्यं। दधि मधु घृतम् आपः धानाः तण्डुलाः इति एवं वाक्यानि नाम द्रव्याणि सन्ति। तत्संसृष्टं प्राजापत्यम् इत्यत्र प्रजापतिदेवतायाः येषां द्रव्याणाञ्च सम्बन्धः प्राजापत्य इति सूक्तार्थकतद्धितप्रत्ययेन ज्ञायते। सूक्तार्थकतद्धितप्रत्ययः सूक्तहविषोः इति सास्यदेवता इति सूत्रेण विहितः तद्धितप्रत्ययः सूक्तार्थे हविरर्थे च भवति इति अस्माभिः पूर्वमेव दृष्टं किल। அதாவது சூக்தம் அப்படிங்கிற அர்த்தத்துலேயும் ஹவிஹிங்கிற அர்த்தத்துலேயும் தேவதா தத்திதம் வரும். அதனால்தான் ஆக்னேயா ஆக்னேயி இருக்கு அப்படின்னு சூக்தார்த்தமாக ஆக்னேய அந்த தத்தித பிரத்தியம் வருது. அதே மாதிரி ஹவிஹி யதாக்னேயா அஷ்டாகபாலः அப்படிங்கிற இடத்துல हविः परतयापि तद्धितप्रत्ययः उपयुक्तः प्रसिद्धमेव। तत्संसृष्टं प्राजापत्यम् इति सामानाधिकरण्यात्। सामानाधिकरण्यं नाम बोध्यत्वसम्बन्धेन एकार्थवृत्तित्वम्. அதுதான் सामानाधिकरण्यம்னு சொல்கிறது. दध्यादिद्रव्यषट्कस्य प्रजापतिदेवतायाः च सम्बन्धः श्रुतः. द्रव्यदेवतासम्बन्धः श्रुतः। तेन यागः अनुमीयते अस्माभिः। द्रव्यदेवता यदि धातुः नास्ति चेदपि यागानुमितिः भवति इति उक्तं किल पूर्वं। तेन अनुमितः यागः विधीयते। विहितस्य यागस्य फलाकाङ्क्षायां पश्यतु। दधिमधुघृतमिति पदे इति वाक्ये किं नास्ति? फलम्। अस्य यागस्य फलं किम् इति न ज्ञायते। ज्ञायते किल। तर्हि फलाकाङ्क्षा भवति। तस्यां फलाकाङ्क्षायां चित्रया यजेत पशुकामः इति वाक्यं फलसम्बन्धविधायकं। फलसम्बन्धं कर्मणः बोधयति। अज्ञातं ज्ञापयति इत्यर्थे विधायकम् इति उच्यते। विधि नाम अज्ञातार्थबोधकः विधि। फलसम्बन्धविधायकं। तत्र फलार्थत्वेन पुनर्विधिः इति तस्य प्राजापत्ययागस्य दध्यादिविचित्रद्रव्यकत्वात्। दध्यादिविचित्रद्रव्यकत्वं प्राजापत्ययागस्य वर्तते इति कृत्वा चित्रापदं कर्मनामधेयं। चित्रापदं कर्मणः नामधेयं भवति। न तु अग्निशोमीयं पशुमालभेत। इदानीं पूर्वपक्षी शङ्कते। फलार्थत्वेन पुनर्विधिः नाम विहितः यागः पुनः अत्र विधीयते इति शङ्का। चित्रया यजेत पशुकामः इति वाक्ये किं विधीयते?
पशुसम्बन्धितया यागः एव विधीयते तर्हि यागस्य फलसम्बन्धः विधीयते इति उच्यते सामान्यतः। यागस्य फलसम्बन्धो विधीयते नाम फलसम्बन्धः यः न ज्ञातः सः इदानीं ज्ञाप्यते। वस्तुतः विधेयत्वं कुत्र फलेन, विधेयत्वं यागे खलु भवति। किन्तु सः यागः दधिमधुघृतम् आपोधानाः इति वाक्येन प्राप्त एव, विहित एव। विहितस्यैव पुनः विधानं कथम् इति चेत् फलार्थत्वेन पुनर्विधिः इति उच्यते। तदेव एवं भवति, फलार्थत्वेन पुनर्विधिः इति। तस्य प्राजापत्ययागस्य दध्यादिविचित्रद्रव्यकत्वात्, दध्यादिविचित्राणि द्रव्याणि सन्ति इति कारणतः चित्रापदं, तर्हि इदं चित्रा इति पदं प्राजापत्ययागनामधेयमिति स्थापितं। तर्हि कथं भवति नाम चित्र इति शब्दस्य प्रजापतिदेवतायाश्च कः सम्बन्धः इति सामान्यतः शङ्का भवति। तदानीम् एवम् उच्यते विचित्रद्रव्यकत्वात्। पश्यतु, दधि मधु घृतम् आपः धानाः इति एवं विचित्राणि द्रव्याणि यस्माद् विहितानि तस्मात् विचित्रद्रव्यकत्वात् चित्रापदं कर्मनामधेयं। तत्र चित्रा इति आकारान्त स्त्रीलिङ्गशब्दः वर्तते। यागः इति पुल्लिङ्गशब्दः, स्त्रीलिङ्गशब्दः वर्तते किल। तदानीं तस्य का उपपत्तिः इति चेत् इष्टिः, यजिधातोरेव निष्पन्नः अयमपि शब्दः। पश्यतु, गमनम् इति नपुंसकलिङ्गशब्दः अपि भवति, गतिः इति स्त्रीलिङ्गशब्दः अपि भवति खलु गमुधातोः। तद्वत् यागः इति यजिधातोः यागः इति पुल्लिङ्गशब्दोपि निष्पन्नो भवति, इष्टिः इति स्त्रीलिङ्गशब्दोपि निष्पन्नो भवति। कथम् इति वैयाकरणान् तादृशान् अनन्तरम् आहूय वयं पृच्छामः। तत्र रूपनिष्पत्तिं ते बोधयन्ति, तत्र अनन्तरं ज्ञास्यामः। तथा च विचित्रद्रव्यकत्वात् चित्रशब्दः इष्टि इति कृत्वा चित्रा इति स्त्रीलिङ्गप्रत्ययः अपि आगतः जातम् इति वाक्यं फलसम्बन्धविधायकं। तत्र फलार्थत्वेन पुनर्विधिः, तदेव मया उक्तं। नाम दधिमधुघृतम् इति वाक्येनापि विहितः एव यागः, पुनः अत्र पशुरूपफलसम्बन्धितया विधीयते, फलार्थत्वेन पुनर्विधिः इति उच्यते। तत् फलसम्बन्धितया पुनः विधीयते इति तस्य प्राजापत्ययागस्य जातं। न तु अग्निशोमीयं पशुमालभेद इति पूर्वपक्षः। पूर्वपक्षी किं वदति, अग्निशोमीयं पशुमालभेद इति वाक्यात् पशुयागः यः प्राप्तः, अयं शब्दः, तेषां शब्दः अपि अत्र श्रूयते वा यूट्यूब् द्वारा। अग्निशोमीयं पशुमालभेद इति वाक्य प्राप्तं पशुयागं यजेत इति अनूद्य चित्रत्वस्त्रीत्वरूपगुणद्वयविधानं न तु इति न विधानम् इति अन्वेति। पश्यतु, पूर्वपक्षी किं कथयति, पशुयागम् अनूद्य तत्र प्राप्तपशुद्देशेन चित्रत्वं स्त्रीत्वम् इति गुणद्वयं विधीयते इति न वक्तव्यं। कुतः, मानान्तरप्राप्तं कर्म उद्दिश्य तत्र अनेकगुणविधाने वाक्यभेदात्। पश्यतु, अग्निशोम्यं पशुमालभेद इति प्रमाणान्तरेण पशुयागाङ्गतया पशुः प्राप्तः, तत्र चित्रत्वं स्त्रीत्वम् इति गुणद्वयविधानं वाक्यभेदम् आपादयति इति उच्यते। अवगतं वा? तदुच्यते प्राप्ते कर्मणि नानेको विधातुं शक्यते गुणः। वार्तिकपङ्क्तिः। कर्मणि प्राप्ते सति, कर्म इति उपलक्षणं भोः। कर्म न, यत्किञ्चित् प्राप्तं चेत् तत्र अनेकविधानं न सम्भवति इत्येव। तत्प्राप्तं यत्किञ्चित् कर्म एव इति निर्बन्धो नास्ति। प्राप्ते कर्मणि इति श्लोके अस्ति, किन्तु प्राप्तं यत्किञ्चित् उद्दिश्य अनेकविधानं न सम्भवति। अवगतं वा? इत्युक्तौ प्राप्तस्य कस्यचित्, प्रमाणान्तरेण प्राप्तस्य कस्यचित् अन्यस्मिन् विधौ अनेकविधाने सति उद्देश्यत्वं न स्वीक्रियते। प्राप्ते कर्मणि नानेको विधातुं शक्यते। कुतः? वाक्यभेदो भवति। पश्यतु, उद्देश्यं तत् एककर्मकत्वम् इति उच्यते खलु।
तत् प्राप्तं चेत् एककर्मकत्वभङ्गः भवति। विधि इत्युक्तौ विधेयस्य अन्वयार्थं पुनः आवृत्तिः कर्तव्यः भवति उद्देश्यस्य, नाम उद्देश्ये विधेयस्य अन्वयसम्पादनार्थं विद्यावृत्तिः कर्तव्या भवति। अयं वाक्यभेदः इति उच्यते। मानान्तरे अप्राप्ते कर्मणि तु एवमस्ति। मानान्तर अप्राप्ते कर्मणि तु अनेक अर्थात् देवता अष्टाकपालपुरोडाश इति एकरूपेण वा स्वीकर्तुं शक्यते। अमावास्या पौर्णमास्याद् अनेकगुणविशिष्टः द्रव्यदेवतासम्बन्धानुमितः यागः विधीयते इति सिद्धान्तः। पश्यतु, प्रमाणान्तरेण कर्म न प्राप्तं चेत् अनेकं विधीयते। यदाग्नेयवाक्ये उदाहरणं पश्यतु, तदेव उदाहरणं। यदाग्नेयो अष्टाकपालोमावास्यायाञ्च इति उत्पत्तिवाक्यमिति कृत्वा एव किं भवति? अग्निदेवता अष्टाकपाल इति शब्देन पुरोडाशद्रव्यम् अमावास्या इत्यादि अनेकविधानं सम्भवति। कुतः? अप्राप्ते तु तदुक्तम् अप्राप्ते तु विधीयन्ते बहवोऽप्येकयत्नतः इति जातं वा? तथा च चित्रया यजेत पशुकामः इत्यत्र किम् उच्यते? चित्रत्व स्त्रीत्वरूपगुणद्वयविधानं नास्ति। अन्येन वाक्येन पशुयागे प्राप्ते पशुयागे गुणद्वयविधानं नास्ति, अपि तु अयं यागस्य नाम भवति। अयं शब्दः यागस्य नाम भवति। चित्रया यजेत। उत्पत्तिवाक्यं तु दधिमधुघृतं। प्राप्तस्य उत्पत्तिवाक्यात् प्राप्तस्य कर्मणः फलसम्बन्धः एव अत्र उच्यते। फलसम्बन्धबोधकवाक्ये तावत् किं भवति? नाम भवति। चित्रया इति नाम एव अस्य यागस्य उच्यते इति सिद्धान्तः। इतः परम् उपरि शङ्कासमाधानं भवति। यथा पशुना यजेत इत्यत्र इति आरभ्य वाक्यभेदं विनैव अन्वयः भवितुं शक्यते वा इति पूर्वपक्षी यत्नं करोति। सः यत्नः निष्फल एव भवति। वाक्यभेदम् अनुक्त्वा इत्युक्तौ वाक्यभेदम् अनङ्गीकृत्य समन्वयः भवता वक्तुं न शक्यः इत्येव अत्र सिद्धान्तो भविष्यति। तत् शङ्कासमाधानम् इत्यादिकम् अग्रिमपाठात् वयं पश्यामः। सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे।